सभी को प्रणाम, नमो नमः। आज हम लघु सिद्धांत कौमुदी का पूर्व कृदंत और उत्तर कृदंत का मूल पाठ करेंगे। श्री गणेशाय नमः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ कृदन्ते कृत्य प्रक्रिया धातुः आतृत्याध्याय समाप्तेर्ये प्रत्यास्ते धातुः परे स्युः। कृदतिङिति कृत्संज्ञा वा स्वरूपो स्त्रियाम् अस्मिन् धात्वधिकारे असरूपो अपवात् प्रत्ययस्य उत्सर्गस्य बाधको वा स्यात् स्त्रियाधिकारोक्तं विना। कृत्याः नुमुल्त्रिचा वित्यतः प्राक्कृतसंज्ञाः स्युः। कर्तरि कृत् कृत् प्रत्ययः कर्तरि स्यात्। तयोरेव कृत्यक्तखलर्थः एते भावकर्मणोरेव स्युः। तव्यतव्यानियरः धातोरेते प्रत्ययाः स्युः। एधितव्यम् एदनीयं त्वया भावे औत्सर्गिकमेकवचनं क्लिबत्वं च चेतव्यश्चयनीयो वा धर्मस्त्वया। केलिमर उपसंख्यानां पचेलिमामाशाः पक्तव्या इत्यर्थः। भिधेलिमा सरलाः भेतव्या इत्यर्थः। कर्मणि प्रत्ययः कृत्य ल्युटो बहुलं क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद्विभाषा क्वचिदन्यदेव। विधिर्विधानं बहुधा समीक्षं चतुर्विधं बाहुलकं वदन्ति। स्नात्यनेनेति स्थानीयं चूर्णं दीयते स्मै दानीयो विप्रः। अचो यत् अजन्ताद्धातोर्यत् स्याच्चेयम् ईद्यति यति परे आत ईत् स्यात् देयं ग्लेयं। पौरदुपधात् पवर्गान्तादुपधाद्यत् स्यात् ण्यतोपवादः शप्यं लभ्यम्। एतिस्तु सास्वृद्रेजुषः क्यप् एभ्यः क्यप् स्यात्। हर्स्वस्य पिति कृति तुक् इत्यः स्तुत्यः शासु अनुशिष्टौ। शास इदं हलोः शास उपधाया इत्यस्यादङि हलादौ किङिति। शिष्यः वृत्त्यः आदृत्यः जुष्यः मृजेर्विभाषा। मृजेः क्यब् वा मृज्यः रिहलोर्ण्यत्। रिवर्णान्ताद्धलन्ताच्च धातोर्ण्यत्। कार्यं हार्यं धार्यं चजोः को घिन्यतोः चजोः कुत्वं स्यात् घितिर्ण्यति च परे। मृजेर्वृद्धिः मृजेरिको वृद्धिः सार्वधातुकार्धधातुकयोः। मार्ग्यः भोज्यं भक्षे भोग्यमन्यत् इति कृत्य प्रक्रिया। अथ पूर्वकृदन्तम् अणुल्त्रिचौ धातोरेतौ स्तः कर्तरि कृदति कर्तर्थे। युवोर्नाको युवु एतयोर्नाको स्तः। कारकः कर्ता नन्दिगृहे पचादिभ्यो लुणि ञचः। नन्दादेर्ल्युः ग्राह्यादिर्णिनिः पचादेरत् स्यात्। नन्दयतीति नन्दनः जनमर्दयतीति जनार्दनः। लवणः घ्रायी स्थायी मन्त्री पचादिराकृतिगणः। ईगुपधय्याप्रकीरः कः एभ्यः कः स्यात्। बुधः कृशः यः प्रियः किरः। आतश्चोपसर्गे प्रज्ञः शुक्लः। गेहे कः गेहे कर्तरि ग्रेहेः कः स्यात् गृहं। कर्मण्ययण् कर्मण्ययुपपदे धातुरणप्रत्ययः स्यात्। कुम्भं करोतीति कुम्भकारः। आतोऽनुपसर्गे कः आदन्ताद्धातोरनुपसर्गात् कर्मण्ययुपपदे कः स्यात्। अणुपवादः आतोलोप इति च। गोदः धनदः कम्बलदः अनुपसर्गे किं गोसन्दायः। मूलविभुजादिभ्यः कः मूलानि विभुजति मूलविभुजो रथः। आकृतिगणोऽयं महिद्रः कुद्रः चरिष्टः अधिकरणे उपपदे कुरुचरः। भिक्षासेनादायेषु च भिक्षाचरः सेनाचरः। आदायेति ल्यवन्तम् आदायचरः। किञु हेतुताच्छील्यानुलोम्येषु येषु द्योत्येषु करोत्यष्टः स्यात्। अतः क्रीकमिकंश कुम्भपात्रकुशाकर्णेष्वनव्यस्य आदुत्तरस्य नव्यस्य विसर्गस्य समासे नित्यं शादेशः करोत्यादेषु परेषु। यशस्करि विद्या श्राद्धकरः वचनकरः। एजेः खस् ण्यन्तादेजेः खस् स्यात्। अरुर्द्विषद्जन्तस्य मुम् अरुषो द्विषो जन्तस्य च मुमागमः स्यात्। खिदन्ते परे
न त्वव्ययस्य शित्वा छवादिः जनमे जयतीति जनमे जयः प्रियवशे वदः कच प्रियं वदः वशं वदः अन्येभ्योऽपि दृश्यन्ते मनिन् क्वनि वनिप् विच् एते प्रत्यया धातुः स्युः नेड् वसि कृति वशादेः कृत् इण् न स्यात् श्रीहिंसायां सुशर्मा प्रातरित्वा विड् वनोरनुनासिकस्यात् अनुनासिकस्यात् स्यात् विजायत इति विजावा ओर्णि अपनयने अवावा विच रुष ऋष हिंसायां रोट रेट सुगण क्विप च अयमपि दृश्यते उखास्त्रत् प्रणध्वत्वाह व्रट सुप्यजातो णिन्यस्ताच्छिल्ये अजात्यर्थे सुपि धातु णिन्यस्ताच्छिल्ये द्योत्ये उष्णभोजी क्विप च अयमपि दृश्यते उखास्त्रत् सुप्यजातो णिनिस्ताच्छिल्ये अजात्यर्थे सुपि धातु णिनिस्ताच्छिल्ये द्योत्य उष्णभोजी मनः सुपि मन्यतिर्णिनिः स्यात् दर्शनीयमानि आत्ममानि खश्च स्वकर्म के मनने वर्तमानान् मन्यते सुपि खस् स्याच्चाणिनिः पंडितमात्मानं मन्यते पंडितं मन्यः पंडितमानि खित्यनव्ययस्य खिदन्ते परे पूर्वपदस्य हरस्वः ततो मम कालिं मन्या कर्णे यजः कर्णे उपपदे भूतार्थे यजिर्णिनिः कर्तरि सोमे नेष्टवान् सोमयाजी अग्निष्टोमयाजी दृशेः क्वनिप् कर्मणि भूते पारं दृष्टवान् पार दृष्ट्वा राजनि युधि क्रियः क्वनिप् स्यात् युधिरन्तर्भावि तन्यर्थः राजानं योधितवान् राजयुध्वा राजकृत्वा सहे च कर्मणीति निवृत्तं सह योधितवान् सह युध्वा सह कृत्वा सप्तम्यां जनेर्डः तत्पुरुषे कृति बहुलम् ङेर्लुक् सर्षीजं सरोजम् उपसर्गे च संज्ञायां प्रजा स्यात् सन्ततौ जने तक्तवतु निष्ठा एतौ निष्ठा संज्ञौ स्तः निष्ठा भूतार्थवृत्तिर्धातोर्निष्ठा स्यात् तत्र तयोरेवेति भावकर्मणो उक्तः कर्तरि क्रीड्यति कर्तरिक्तवतुः उकावितौ स्नातं मयास्तु तस्त्वया विष्णुः विश्वं कृतवान् विष्णुः रथाभ्यां निष्ठा तो नः पूर्वस्य च दः रथाभ्यां परस्य निष्ठा तस्य नः स्यात् निष्ठापेक्षया पूर्वस्य धातुर्दस्य च श्रीहिंसायां रीत इत् रपरः णत्वं शीर्णः भिन्नः छिन्नः संयोगादेरातो धातुर्यण्वतः निष्ठा तस्य नः स्यात् द्राणः ग्लानः ल्वादिभ्यः एकविंशतेर्लूयादिभ्यः प्रागवत् लूनः ज्या धातुः गृहीज्यति सम्प्रसारणं हलः अङ्गावयवाद्धलः परं यत् सम्प्रसारणं तदन्तस्य दीर्घः जीनः ओदितश्च भुजो भुग्नः ट्वोस्वी उत्सूनः शुषः कः निष्ठा तस्य कः शुष्कः पचोवः पक्वः क्षयिक्षये क्षायोमः क्षामः निष्ठायां शेटि निर्लोपः भावितः भावित्वान् दृह हिंसायां दृढ़ स्थूलबलयोः स्थूले बलवती च निपात्यते दधातिर्हिः तादौ किति हितं दोदद्घोः घूसंज्ञस्य दा इत्यस्य दत्स्या तादौ किति चर्त्वं दत्तः लिटः कानज्वा क्वसुश्च लिटः कानच् क्वसुश्च वास्तः तङ्गानावात्मने पदं चक्राणः मोश्च मान्तस्य धातोर्नत्वं मोह परतः जगन्मान् लटः सत्रिशानचावा प्रथमा समानाधिकरणे अप्रथमान्तेन समानाधिकरणे लट् एतौ वास्तः शबादि पचन्तं चैत्रं पश्य आने मुक् अदन्ताङ्गस्य मुगागमः स्यादाने परे पचमानं चैत्रं पश्य लडित्यनुवर्तमाने पुनर्लट् गृह्णात् प्रथमा समानाधिकरण्येऽपि क्वचित् सन्द्विजः विधिः चतुर्वशुः व्यक्तिः परस्य चतुर्वशुरादेशो वा विदन् विद्वान् तौ सत्रिशानचौ सत्संज्ञौ स्तः दृढः सत्त्वा व्यवस्थितविभाषेयं तेन प्रथमा समानाधिकरण्ये प्रत्योदरपदयोः सम्बोधने लक्षणहेत्वश्च नित्यं करिष्यन्तं करिष्यमाणं पश्य आक्वेस्ते तच्छील तद्धर्म तत्साधुकार्येषु पिपमभिव्याप्य वक्ष्यमाणः प्रत्ययास्तच्छीलादिषु कर्तृषु बोध्यः त्रीन् कर्ताकटान् जल्पभिक्षाकुट्टलुण्टवृङ्गः शाकन् श्रः प्रत्ययस्य प्रत्यस्यादिः श इत्संज्ञः स्यात् जल्पाकः भिक्षाकः कुट्टाकः लुण्टाकः वराकः वराकी सनासन् स भिक्ष ऊः चिकीर्षुः आशंसुः भिक्षुः
भ्राज भाष ध्रुवीद्युतोर्जिप्रीजुग्रावस्तुवः क्विप् बिभ्राट्भः राल्लोपः रेफास्वोर्लोपः क्वौ झलादौ किङिति धुः विद्युत् उर्क्पुः दृशिग्रहणस्यापकर्षा जवते दीर्घः जुः ग्रावस्तु क्विब् वचि प्रच्छायतस्तु कटप्रोजुश्रेणां दीर्घो सम्प्रसारणं च वक्तीति वाक् क्षोः षूड् च स्तुकस्य च सेवस्य च कर्मात् स ऊठ् इत्यादेशौ स्तो नुनासिके क्वौ जलादौ च किङिति पृच्छतीति प्राट् आयतं स्तौतीति आयतस्तुः कटं प्रवर्ते कटप्रुः जोरुक्तः श्रयतं हरिश्रीः दाम्नि सस यो युजस्तु तुदशीषि च मिह पतदसनः कर्णे दबादिः स्यात् दबादिः ष्टन् स्यात् करणार्थे दात्यनेन दात्रं नेत्रं तीतुत्रथ शिशु शरकसेषु च येषां दशानां कृत्प्रत्यानाम् इण्ण शस्त्रं योत्रं योक्त्रं स्तोत्रं तोत्रं क्षेत्रं क्षेत्रं मेढ्रं पत्रं दंष्ट्रा नद्धि अर्तिलूधु सुखन सहचर इत्रः अरित्रं लवित्रं धुवित्रं सवित्रं खनित्रं सहित्रं चरित्रं पुंवः संज्ञायां पवित्रम् इति पूर्वकृदन्तम् अथोणादयः किर्वा पाजी मिश्र श्राद्ध सुभ्य उण् करोतीति कारुः वातिति वायुः पायुर्बुधं जायुरौषधं मायुः पित्तं स्वादुः साधनोति परकार्यमिति साधुः आशु शीघ्रम् उणादयो बहुलम् एते वर्तमाने संज्ञायां च बहुलं स्युः केचिद् विहिता अप्यूह्यः संज्ञासु धातुरूपाणि प्रत्ययाश्च ततः परे कार्याद्विद्यादनुबन्धमेतच्छास्त्रमुणादिषु इत्युणादयः।